इमां स्तोममर्हते जातवेदसे रथामिमसम्माहे मामनीषया भद्रायिणः प्रमादिरस्य संसज्जग्ने लक्ष्ये मारीषामाभयम् तव तस्मै त्वमायजसे ससाधच्च नर्वाक्षे जिदधाते सुबीजम् सतूतावनैनामस्मात्यम् हतिरग्ने सख्ये मारीषामाभयम् तव सकेमत्वा समिधम् साधयासि यस्ते देवा हविरसञ्चाहूतम् त्वादित्या आवहताभ्यो पुष्पस्यग्ने सख्ये मारीषामाभयम् तव भरामेध्वम् प्रणवामा हवीम् श्रीते चिदयन्तः पर्वणाभयम् जीवतमे प्रतनम् साधयाधियोग्ने लक्ष्ये मारीषामाभयम् तव निशाम् गोप अस्य चरन्ति जन्तवोऽद्विपच्चययुतचतुष्पदक्तुभिः चित्रप्रकेतवृषसो महास्यग्ने लक्ष्ये मारीषामाभयम् तव त्वमद्भर्यऋतहोदाजिभूर्यः प्रसास्तापोता जनुषा पुरोहितः विश्वा विद्वान् आर्विद्याधीरपुष्यस्यग्ने लक्ष्ये मारीषामाभयम् तव यो विश्वतः सुप्रतीकः सजङ्गसि दूरे चित्सन्धनि दिवादिरोचसे रात्र्याश्चिदन्धो अतिदेवमस्यग्ने लक्ष्ये मारीषामाभयम् तव पूर्वो देवा भवतु सन्नतो रथोऽस्माकम् संसो अभ्यस्तु दूढ्याः तदा जानीतोतपुष्यतामसोऽग्ने लक्ष्ये मारीषामाभयम् तव वधैर्दुःशंसाम् अवदूढ्यो यहि दूरे भाजे अन्तिभागे चिदत्रिणाः अथा यज्ञाय गृणते सुरम् गृध्यग्ने लक्ष्ये मारीषामाभयम् तव यदयुक्ता ऋडारोहिता रथे वातजूता वृषभस्येव ते रवाः आदिन्वजिवनिनो धूमकेतुनाग्ने लक्ष्ये मारीषामाभयम् तव अधस्वनादुतमेभ्यः पदत्रिणा द्रक्षायत्ते यपसादो व्यस्थिरन् सुगन्धत्ते तावकेभ्यो रथेभ्योऽग्ने लक्ष्ये मारीषामाभयम् तव अयम् मित्रस्य वरुणस्य धाय देव जाताम् मरुताम् खेलो अद्भुतः मृणासु नो भूत्वेषाम् मनः पुनरग्ने लक्ष्ये मारीषामाभयम् तव देवो देवानामसि मित्रो अद्भुतो वसुर्वसो नामसि चारुरध्वरे शर्मन् श्यामतव सप्रथस्तमेऽग्ने लक्ष्ये मारीषामाभयम् तव तत्ते भद्रम् यत्समिद्धस्वेदमे सोमाहुतो जरजे मृळयत्तमः तथा शिरत्रम् द्रवीणम् च दाशुषेऽग्ने लक्ष्ये मारीषामाभयम् तव यस्मै त्वम् सद्रविनो ददासो नागास्त्वमदिते सर्वदाता यम् भद्रेण समसा चोदयासि प्रजावताराधसा ते स्याम स त्वमग्ने सौभगत्वस्य विद्वानस्माकमायुः प्रतिरेण देव तन्नो मित्रो वरुणो वावहन्तामदेभिः सिन्धुः पृथिवी उदद्यौः भद्रन्नो अपि वातयमनाः